Namaste. So, in last class, we had seen introduction of Karna from Mahabharata. So, we had analyzed how Karna is in actual form and how his enemies like Bhishmacharya and Yudhishthira also praises him, saying that he was a Pakshinam Arthasangasya Kalpavruksha Nipatitah, says Yudhishthira. He was a Kalpavruksha. Whatever, whoever used to come and ask Karna, Karna used to provide by any chance. And Bhishmacharya also says, I haven't seen a Veer like you. You are like Amaropamam. So this is how Bhishmacharya also praises him. Nat sadrusho tvaya kaschit purusheshu amaropamam kulabhed bhayachaham sada parushamev uktavan. I never wanted to say bad things or bad words to you, but what happened? I used to think about my Kulam, Kula Bhayat, because of the fear of Kula Bhaya, that my dynasty, my Kulam is going to get destroyed because of some reason. That's how I used to say something to you. That is how lastly Bhishmacharya also says to Karna. Then we saw various gunas or his qualities of Karna. Now let's move what Bhasa actually picturized in his Karna Bharam. Mm, First shloka, we are in first shloka. So let's see. Hmm. Karna Bharam. Nandhyante tatah pravishati Sutradhara. Sutradhara is coming. And first shloka is uttered by Sutradhara. Sutradhara is saying, नर मृगपति वर्ष्मा लोकण भ्रांत नारी नर दनुज सुपर्व व्रात पाताल लोक करज कुलिश पाली भिन्न दैत्येन्द्र वक्षा सुर रिपु बलहंता श्रीधर अस्तु श्रिये वह. So even though we are looking big words, but we know how to do samasa vigraha. नर मृगपति वर्ष्मा लोकण भ्रांत नारी नर दनुज सुपर्व व्रात पाताल लोक. This is one word. So how to split that one by one अर्थानुरूपम तत्र विग्रह समास विग्रह कर्तव्य. प्रथमं तत्र मृगपति. मृगपतिः कः? मृगाणां पतिः मृगपतिः साक्षात् सिंहः इति तस्य अर्थः भवति. मृगाणां पतिः मृगपतिः. पुनः कीदृशः अयमस्ति? नरश्चासौ मृगपतिश्च नरमृगपतिः इति कुर्मः. One who is in the form of nara also in the form of mrugapati simha. So half body of simha and half is manushya body. Okay. Varshma in the sense body. So naramrugapatehe varshma. Varshma in the sense body. Shariram vigraha iti artha. Naramrugapatehe varshma. Here I will show samas also. So मृगाणां पतिः मृगपतिः षष्ठी तत्पुरुष समास. नरश्चासौ मृगपतिश्च नरमृगपतिः. कः समास अयं? कर्मधारय. चासौ, whenever चासौ word comes, you have to understand this is कर्मधारय समास. तस्य, तस्य कस्य? नरमृगपतेः वर्ष्म. वर्ष्म in the sense body. वर्ष्म, वर्ष्म. नरमृगपति वर्ष्म. तम तम नरमृगपति वर्ष्म in the sense body. शरीरम नरमृगपति शरीरम आलोकनेन आलोकनेन दर्शनेन भ्रान्तः. भ्रान्तः नाम चकितः. चकितः आश्चर्यान्वितः. यत्किमपि शब्दः तत्र भवति किं कुर्मः? एकैकस्य शब्दस्य कृते अपरः संस्कृत शब्दः अन्वेष्टव्यः. जहां जहां आपको जो जो नए शब्द दिखाई दे उनके साथ उनके सदृश जो भी आपको शब्द आपके मन में आते हैं वो रखने का प्रयास करिएगा. वैसे ही आप भी भाष्य लिख पाएंगे, आप भी श्लोक का अर्थ कर पाएंगे, है ना. तम तम नरमृगपति शरीरम अथवा नृसिंह शरीरम
आलोकनेन आलोकनेन दर्शनेन दर्शनेन भ्रान्तः चकितः आश्चर्यान्वितः इति अर्थः आश्चर्यान्वितः के आश्चर्यान्वितः पूर्ण समस्त पदं पुनः अग्रे आयाति नारीश्च अथवा नार्यश्च बहुवचनं शक्यते नार्यश्च नराश्च दनुजाश्च सुपर्वानश्च समस्त पदं भवति इतरेतर द्वन्द्वः भवति नारी नर दनुज पर्वाणः सिंगुलर नारी नरश्च इत्यपि कर्तुं शक्यते बहुवचनमपि कर्तुं शक्यते बहुवचनं क्रियते चेत् इतोपि वरं नार्यश्च नरश्च दनुजश्च सुपर्वाणश्च नारी नर सुपर्वाणः तेषां व्रातः व्रातः समूहः ग्रुप इति अर्थः समाहारः समूहः इति अर्थः तेषां व्रातः पुनः किं पाताललोकः अपि तत्रैव ऐड् करणीयः पाताललोकश्च इति कृत्वा नारी नर दनुज पर्व व्रात पाताललोक इति समस्तपदं भविष्यति पुनः करजः करजः नाम किं करात् जायते इति करज करज नाम नखः नखः इति अर्थः करज कुलिशपाली तत्र करजाः कुलिश इव इति कुर्मः करजाः नखाः कुलिश नाम वज्रम् इव इति अर्थः एतत् जातं पुनः करज कुलिशपाली इति शब्दः अस्ति खलु करज कुलिशपाली भिन्न दैत्येन्द्र वक्ष इति श्लोकात् अयम् इदं पदं स्वीकृतं थर्ड पंक्ति तीसरा पाद है ना तो करज कुलिशपाली भिन्न दैत्येन्द्र वक्षास्य विग्रह वाक्यं करणीयं करात् जायन्ते बहुवचनं करणीयम् एकः क्रियते चेत् करजः ते करजाः ते कीदृशाः सन्ति करजाः कुलिशम् इव करजाः कुलिशम् इव कुलिशं नाम किं वज्रम् इव कुलिश इत्यस्य वज्रम् इव करकुलिशाः इति अभूत् तेषां पाली पाली इत्यस्य अर्थः भवति अग्रभागः अग्रभागः पाली इत्यस्य अग्रभागः इति अर्थः करजकुलिशपाली अग्रभागेन अधुना शब्दः समस्तपदं भवति करजकुलिशपाली एतावता जातं करात् जायन्ते इति करजाः करजाः कुलिशम् इव करजकुलिशाः तेषां पाली करजकुलिशपाली एतावता रूपं जातम् अधुना पुनः तया तया पाल्या अग्रभागेन करजकुलिशपाल्या भिन्न दैत्येन्द्र वक्ष इति वक्तव्यम् इति कृत्वा पुनः भिन्न दैत्येन्द्र वक्ष इत्यत्र विग्रहं कुर्मः दैत्येन्द्र अत्र कः विग्रहः कथं विग्रहः दैत्यानाम् इन्द्रः दैत्यानाम् इन्द्रः इन्द्रः इत्यस्य स्वामी इति अर्थः अत्र दैत्यानाम् इन्द्रः कः समानपदः दातव्यः हिरण्यकश्यपुः दैत्येन्द्रः नाम हिरण्यकश्यपुः तस्य किं जातं भिन्नं भिन्नं वक्षः भिन्नं दैत्येन्द्राणाम् अथवा दैत्येन्द्रस्य वक्षं भिन्नं कृतं केन नृसिंहेन तस्य कृते अधुना किं कुर्मः करजकुलिशपाल्या भिन्न दैत्येन्द्र वक्षा one who has torn apart the vakshasthalam of Hiranyakashipu. So that samastapadam we need to see. दैत्येन्द्रः दैत्यानाम् इन्द्रः दैत्येन्द्रः भिन्नं भिन्नं विदारितं किं विदारितं दैत्येन्द्रस्य ओके अगेन दैत्येन्द्रः दैत्येन्द्रस्य वक्षं वक्षः दैत्येन्द्रस्य वक्षः इट बिकम्स दैत्येन्द्र वक्षः ओके नाउ भिन्नं दैत्येन्द्र वक्षम एन सह पुरुषः भिन्न दैत्येन्द्र वक्षाः इति भविष्यति बहुव्रीहि अन्ते गत्वा अत्र बहुव्रीहि भविष्यति
भिन्नम अथवा विदारितम दैत्येन्द्र वक्षम दैत्येन्द्र वक्षः येन सह नृसिंहः इति अर्थः। अस्य पदस्य नृसिंह इत्येव अर्थः अस्ति तावदेव। ओके, कथं विदारित। महोदय अत्र वक्षः केन कारणेन उक्तं? वक्षः बहुवचने? वक्षः नास्ति तत्र, बहुव्रीहि कुर्मश्चेत् पुल्लिङ्गे यद्यपि वक्षस् नपुंसकलिङ्गशब्दः तथापि पुल्लिङ्गे तस्य नचिकेतस् तद्वत् रूपं प्रचलिष्यन्ति, नचिकेताः इति पुल्लिङ्गे भवति खलु। बहुव्रीहि कुर्मश्च पुल्लिङ्गत्वम् आनेतव्यं, पुल्लिङ्गित्वे भिन्नदैत्येन्द्र वक्षाः, एकवचनम् एव तत्र, सिङ्ग्युलर् वर्तते। क्षम्यतां महोदय, किञ्चित् विलम्बेन आगतोऽस्मि। कुलिशम् इत्युक्ते किं, पुनः वदतु एकवारं। कुलिशम् एते स्मरन्ति, वदन्तु कुलिश इत्यस्य कः अर्थः? वज्रमेव, वज्रमिव। वज्रम्, वज्रम् इति अर्थः। करजाः नखाः, कीदृशाः नखाः सन्ति भगवतः? वज्रम् इव, वज्रकठोराः नखाः इत्यर्थः। धन्यवादः धन्यवादः। So भिन्न दैत्येन्द्र वक्ष, he has torn upon his शरीरम अथवा वक्षस्थलम, केन अथवा कया? करज कुलिश पाल्या, so with the agrabhaga of karaj kulisha. Agrabhaga in the sense, what is the English word for that? Front portion. Through the front portion of his nails, he torn upon the vakshasthalam of Daityendra Hiranyakashapu. Now next padam is Sura Ripu Bala Hanta. Now what to do? Big padam is there. Again, we have to do samasa of some, according to artha. For example, first pada is Sura Ripu, means what? Sura Ripu means सुराणां रिपुः, सुररिपुः, सुराणां रिपुः सुररिपुः। सुरनाम तत्र विग्रहकरणवेलायां भाष्यलेखनपद्धति कीदृशी भवति एकवारं वदामि, तेन पुनः सम्यक् ज्ञानं भविष्यति। किं कुर्वन्ति? सुररिपुबलहन्त इति पदमस्ति। तत्र पूर्वं सुररिपु इति विग्रहवाक्यं वयं वदामः, किन्तु भाष्यकाराः यत् मल्लिनाथः अथवा यत्किमपि भाष्यं लिखति आचार्याः, ते किं कुर्वन्ति? सुराणां रिपु इति न वदन्ति, सुराणाम् इत्यस्य कृते अपरः शब्दः दीयते, देवानां। पुनः रिपुः इति शब्दः अस्ति खलु समस्तपदे, रिपुः शत्रुः। एवं ते भाष्यं लिखन्ति, कथं? सुराणां नाम देवानां, रिपुः नाम शत्रुः, समस्तपदं पुनः भविष्यति सुररिपुः इति अभूत्। पुनः बलहन्ता, अत्र पुनः समास विग्रहं कुर्मः। हन्ति इति हन्ता, तृच् प्रत्ययान्त रूपं कृत्वा हन्त्र इति शब्दः हन् इति धातोः निर्मीयते, हन्ता। कस्य हन्ता? बलेन वा? न, ओके, अत्र मयापि सम्यक् न लिखितम्। हन्ता नाम मारयिता, धारणकर्ता। हन्ता, कस्य हन्ता? बलस्य। बल नाम किम? बल नाम सेना, रिपुबलम। बल इत्यस्य अत्र सेना इति अर्थः करणीयः। बलस्य हन्ता समस्तपदं भवति बलहन्त। करेक्ट, बलहन्त इति समस्तपदम्। अधुना सुररिपु प्लस बलहन्त, अत्र पुनः एकः समासः करणीयः। कः समासः भविष्यति? षष्ठी तत्पुरुष वा? षष्ठी तत्पुरुषे सुररिपोः नाम हिरण्य, सुररिपोः बलहन्ता। जातं। पश्यन्तु, समस्तपदे किं किम् अस्ति? सुररिपु बलहन्ता इति पदमस्ति। सुराणां रिपुः सुररिपुः नाम हिरण्यकश्यपुः। हिरण्यकश्यपोः बलं हन्ति वन हु
kills the Sena of Hiranyakashipu. It's called Suraripu Balahanta. जातम् अग्रिमं पदमस्ति श्रीधरः तस्य तत्र कथं करणीयम् श्रियं धरति इति श्रीधरः one who holds Lakshmi, one who bears Lakshmi, or one who is along with Lakshmi. वह अस्माकं श्रिये अस्तु कल्याणाय अस्तु. So everything might be clear now. Nara Mrigapati Varshma means body, Alokana means drishti. By that Alokanena Darshanen Bhantaha Chakitaha Ashcharyajanitāha Nari, Nara, Dhanuja, Suparna, Vrata, Patala Lokah. All these people were surprised because they haven't seen the kind of Purusha. First time they are looking, oh, he has the body of, human being. Also he wears the form of lion. So itah पूर्वं कदापि तथा न जातम् इतः परमपि तद्वद् न भविष्यति इति कृत्वा आश्चर्यचकिताः इत्यर्थः. तादृशः भगवान् श्रीहरिः भगवान् श्रीधरः अस्माकं कल्याणाय भवतु इति अर्थः. इति जातम्. अत्र सूत्रधारेण मङ्गलाचरणं कृतम्. अधुना अग्रे किमस्ति अग्रे इतोपि प्रचलति. एकः प्रश्नः महोदय अत्र कीदृशः आचरणम् अस्ति अत्र आशीर्नमस्क्रिया किं वक्तुं शक्नुमः अत्र यदा कल्याण नाम शिष्यस्य अथवा गुरोः कल्याणम् इष्यते तत्र आशीर्रूपमङ्गलाचरणम् ओम सहना भवतु इत्यत्र शिष्यस्य अपि गुरोः अपि अत्र तु सर्वेषाम् अस्माकं श्रेये भवतु आशीः इष्यते खलु आशीर्वादः इष्यते इति कृत्वा आशीर्वादरूपमङ्गलम्. ओके उत्तमं धन्यवादः महोदय. जी एवं अधुना नाटकं प्रचलति. एवं आर्यं क्षम्यता एवं आर्यमिश्रान् विज्ञापयामि. अये किं नु खलु मयि विज्ञापनव्यग्रे शब्दः एव श्रूयते. Now what he is doing, he's after the Mangalacharanam, he is telling something. And aham vijñapayami, I will let him know. And then he hears the word, Ay, kinnu khalu mayi vijñapana vyagre shabda iva shruyate. This is the famous line of Bhasa. In whole, there are 13 dramas of Bhasa. So in each drama, you will find this kind of line of Sutradhara. After the Mangalacharanam shloka, he will say, oh, I am hearing something, because nobody else. So in drama, there is a rule. You cannot bring a character who is not known or kim uchyate tasmin vishaye. Aviditam purusham na praveshayat. Like that, there is some rule. So character should be introduced first. So for introducing, he just doing this kind of action. Oh, I am hearing something. Means what? There is going to be someone who is going to come on stage. So this is how Anga Pashyami. Let me see that. Anga is like oh, let me see that. This kind of prayoga he has done. And then in Nepatya, in that Nepatya, Bhoho, Nivedyatam, Maharajaya, Angeshwaraya. Now some Sainika is coming there and he is telling, oh, inform the king of Angadesha. So who is the king of Angadesha? Nepatya means curtain. Nepatya means curtain. So now, the first line is clear, right? Evam Arya Mishran aham kim karomi Vijñapayami Nivedayami. So this is how he is stating. Okay. First line is clear, right? Is there any thing to ask? No, simple line only. So this is the line from behind the curtain. He is telling, oh, Maharaja Angeshwaraya,
निवेद्यताम् इत्यादिकम्। नाउ नेपथ्य किन्नु इति पदस्य विवरणं कथं भवति महोदय? किन्नु किं तत्तु एवम् अव्ययम् अव्ययं वर्तते, तत्र विशेषं किमपि न। नु किं नु खलु। ओके, what is this? Bho bho nivedyatam. So this part is not from uh, this Karanabharama. This part is taken from something else. I have just put it. Nepatya can be the curtain. Nepatya can be vastram also, and Nepatya can be that kushalava gruham, the green room. So Nepatya can be taken as curtain or green room. So there is some noise. Let me hear that. That is how Sutradhara told, and he left that stage. Now who is entering? The Sainika is entering, and he is saying, Bho, Nivedyatam Maharajaya Angeshwaraya. Then again, Sutradhara is saying, Bhavatu, Vidnyatam. Now he understood, oh, now I come to know that there is some noise created by some Sainika, and he has come here to inform Angadesha king, the Karna, who wants to inform something to Karna. So that is how he says, now, oh, I understood what has happened. What has happened? Sangrame tumule jate karnaya kalitanjalihi निवेदयति सम्भ्रान्तः भृत्यो दुर्योधनाज्ञया. Now this is how he says a shloka and he goes away from that stage. Okay, now what he is saying? Sangrame tumule jate karnaya कलितांजलिः निवेदयति सम्भ्रान्तः भृत्यो दुर्योधनाज्ञया. Now what is the kriya pada here in this shloka? So whenever we find such kind of shloka, first you need to get kriya pada. If you get kriya pada, you will understand the kartru padam, karma padam, everything, and the adhikaran rest of the part. What is the kriya pada? निवेदयति निवेदयति निवेदयति. कः निवेदयति? भृत्यः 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 निवेदयति. कीदृशः भृत्यः निवेदयति? सम्भ्रान्तः सम्भ्रान्तः. इतोपि कीदृशः? कलिताञ्जलिः कलिताञ्जलिः सम्भ्रान्तः भृत्यः निवेदयति. कस्मै निवेदयति? दुर्योधनाय न न कर्णाय कर्णाय इति कर्णाय निवेदयति. कुत्र निवेदयति? सङ्ग्रामे वस्तुतः संग्रामे इति न वक्तव्यम्. संग्रामे तुमुले जाति इति सति सप्तमी वर्तते. कुत्र इति प्रश्नं न सम्भवति तत्र. दुर्योधन आज्ञया सम्भ्रान्तः कलिताञ्जलिः भृत्यः कर्णाय निवेदयति. कदा निवेदयति इति वदामः. कदा, कुत्र इति न, कदा. कदा निवेदयति? संग्रामे तुमुले जाते. सति सप्तम्याः उपयोगः समय दर्शनार्थं भवति. संग्रामे तुमुले जाते. संग्रामे युद्धे. तुमुले नाम यत्र संग्रामे महद्ध्वनिः सञ्जातः. तुमुलः नाम महान् ध्वनिः. महती ध्वनिः वा महान् ध्वनिः पुल्लिङ्गः भवेत्. महान् ध्वनिः यदा अभूत् तदा दुर्योधनाज्ञया. Now he is not in battlefield. Who? Karna. Now Duryodhana is telling, go and let him know that Sangrama has begun. Okay, this is how. So Sangrame tumule jate Karnasya kalitanjalihi. Kalita anjalihi yena सह कलितांजलिः बहुव्रीहि समास. ओके. निवेदयति सम्भ्रान्त. महोदय एकः प्रश्नः शङ्का अस्ति वा? पृच्छामि वा? मां पृच्छन्तु. अत्र भो भो निवेद्यतां महाराजाय अङ्गेश्वराय अतः चतुर्थी विभक्तेः प्रयोगः कृतः दृश्यते. आम् तत्र यत्किमपि केन कारणेन चतुर्थी अत्र? यत्र निवेदनं नाम
विशेषतया किमपि वक्तव्यमस्ति तदा चतुर्थी उच्यते। सूत्रं तु अधुना अहं न स्मरामि, किन्तु अहं ग्रुप् मध्ये स्थापयिष्यामि। अस्तु महोदय। What was the question? Why he didn't use द्वितीया, why he used चतुर्थी विभक्ति, महाराजाय अंगेश्वराय इति। चतुर्थी विभक्ति मध्ये अस्माभिः सूत्राणि अपि दृष्टानि, किन्तु पुस्तकं तत्र दूरं वर्तते, अनन्तरं वदिष्यामि अहम्। अस्तु। Then by saying this shloka, Sutradhara left the stage. Nishkranta. Okay. Now next. प्रस्तावना प्रस्तावना अभूत ततः प्रविशति भटः भटः सैनिकः। अगेन ही सेइंग सेम लाइन, भो एक्चुअली भो विसर्ग हैज ड्रॉप्ड। भो निवेद्यताम निवेद्यताम महाराज अंगेश्वराय। किं निवेद्यताम? युद्धकाल उपस्थितः इति, युद्धकालः उपस्थितः इति महाराजाय अंगेश्वराय निवेद्यताम इति। same line, just yuddhakalah upasthitah, that padam is added. Okay. Now next shloka is nice. Malini vrittam is there. Nanamaya yuteyam malini bhogi lokaihi. This is how that vritta's lakshanam goes. कवितुरगरथस्थै पार्थकेतो पुरस्तात् मुदित नृपति सिंहैः सिंहनादः कृतोऽद्य त्वरितमरिनिनादैर्दुस्सहं लोकवीरः समरमधिगतार्थः प्रस्थितो नागकेतुः। Okay, now we'll see Anvaya first. We'll understand the meaning of shloka, then we will do Samasa Vigraha. Adya means today. Adhuna iti api shakyate. पार्थकेतोः पुरस्तात् नाम अर्जुनस्य यः ध्वजः वर्तते, ध्वजः ध्वजस्य पुरस्तात् अग्रे करितुरगरथस्थैः, those who are sitting on the kari, ratha and turaga. Okay. Mudita nrupati simhai, how they are, those kings, mudita, they are happy, and what they did, simhanadaha kritaha, they did simhanada, they just roared, right? दुस्सह लोकवीरः, दुस्सहं लोकवीरः इति भवेत्। दुस्सहं लोकवीरः नाम दुर्योधनः अरिनिनादैः शत्रुनिनादैः, पांडव पक्षतः अयं ध्वनिः सञ्जातः इति ते वदन्ति, भासाः वदन्ति, भासः वदति। अरिनिनादैः अधिगत अर्थः, now Duryodhana has understood the prayojana that they are going to fight. नागकेतुः नागः केतुः यस्य सः नागकेतुः दुर्योधनः त्वरितं समरं प्रस्थितः. Now Duryodhana has gone to the war. So this is how he brought that message. Okay, so now let's see one pada. First pada is Kari Turaga Rathasthaihi. Tishtati iti sthaha. Tishtati iti sthaha. Now Rathasthaha means what? Rathe tishtati iti rathasthaha. So this is how samasa is going to go. Then what to do? Kari karayashcha तुरगाश्च रथाश्च इतरेतर द्वंद्व क्रियते चेत् बहुवचनं किं भविष्यति? करतुरग रथाः जातं। कर रथ करि तुरग रथाः इति रूपं जातं। तेषु करि रथ तुरग रथेषु स्थिताः तिष्ठन्ति इति करतुरग रथस्थाः इति रूपं लभते। ओके, तैः करि तुरग रथस्थैः, this is the adjective of those people who are sitting on elephant. Those who are sitting on turaga means ashwa,
तुरं गच्छन्ति इति वेगेन गच्छन्ति इति अश्वाः तस्य तुरगाः मीन्स अश्वाः Ratha, you know. So those who are sitting on elephant, horses, and Ratha, those people, they had done something. What Simhanadam Kritodyaha. This is how it is going to go. So first pada is clear, right? Next pada. Parthaketoho. अत्र पार्थकेतोः पुरस्तात् इति पदमस्ति पार्थकेतोः इत्यत्र कः समासः पार्थस्य केतुः षष्ठी तत्पुरुष षष्ठी तत्पुरुष पार्थस्य केतुः पार्थकेतुः तस्य पुरस्तात् पार्थकेतोः पुरस्तात् means what is the meaning of this sentence पार्थकेतोः पुरस्तात् in the front of that Arjuna's dhwaja अथवा Arjuna only chariot. Partha Ketu can be taken. Ketu can be taken as Sreshta. So Partha Sreshta means Arjuna. That is how also we can take. But Partha Ketoho means Parthasya yah dhvajah dhvajasya purastat. Kim kritah mudita nrupati simhaihi. Now here you have to do vigraha. How to do mudita nrupati simhaihi. Nrupati Simha. Here, what would be the Samasa Vigraha? Nrupati Simha. नृपति सिंह इव अवधारणा पूर्व उपमान उत्तरपद उपमान उत्तरपद नृपतयः सन्ति कीदृशाः नृपतयः सिंहः एव सिंहाः एव नृपतयः वीराः सन्ति खलु इति कृत्वा वीरत्वं प्रदर्शनाय सिंहस्य उपमा दीयते सो नृपति सिंहाः नृपतयः सिंहाः एव नृपति सिंहाः पुनः कीदृशाः ते मुदिताः मुदिताश्चासौ मुदिताश्च ते नृपति सिंहाः च मुदित नृपति सिंहाः तैः सिंहनादः अद्य कृतः so now this is the adjective of kings which kind of kings those who are sitting on kari ratha turaga those who are mudita they are ananditaha why because yuddham is not prapya easily cannot be obtained easily those who are fortunate they only get the chance of fighting so this is how when the kala yuddha kala has arisen they were very happy because they have to show their vigor and all so muditaha nrupati simhaha and what they did simhanadah krutodhyah simhanadah सिंहस्य नादः सिंहस्य नाद अथवा सिंहम सिंहः इव नादः सिंह जैसी गर्जना कृतः अद्य अद्य now see अन्वय is going to go अद्य पार्थकेतोः पुरस्तात् महोदय क्षम्यतां महोदय सिंहनादः इति बहुव्रीहि अपि भवेत् खलु सिंहस्य नाद इव नादः यस्य सः या येषां ते न अत्र मुख्यपदं किं नादः कृतः ध्वनिः कृतः इति मुख्यपदं नादः इति कृत्वा बहुव्रीहि तत्र न भवति सिंह क्षम्यतां महोदय नास्ति समस्या न तद्वत् प्रश्नाः भवेयुः हा अग्रिमा पङ्क्ति अधुना हा त्वरितम् अरिनिनादैः दुस्सहं लोकवीरः समरमधिगतार्थः प्रस्थितः नागकेतुः नागकेतुः प्रस्थितः कीदृशः नागकेतुः नागकेतुः पूर्वं करणीयं नागकेतुः नाम किम् नागकेतु यस्य सः नागः केतौ यस्य सः केतुः नाम केतौ यस् नागः हस्तिः गजः
केतुः केतौ ध्वजे यस्य सह नाग केतुः, जिसके ध्वज पे नाग का चिन्ह है, नाग इन द सेंस हाथी का चिन्ह है, उसको बोलते हैं नाग केतुः। दुर्योधनः सः प्रस्थितः, पुनः कीदृशः दुर्योधनः, समर समरम अधिगतार्थः, समरस्य प्रयोजनं ज्ञातं, किमर्थं युद्धं भविष्यति इति। पुनः कीदृशः नागकेतुः, लोकवीरः नागकेतुः, लोकानां वीरः लोकवीरः। पुनः कीदृशम्, अरिनिनादैः दुस्सहं, नाउ ही इज नॉट एबल टू बियर अरिनिनाद, अरिणां निनादः, तो पांडव पक्षतः अल्सो ध्वनिः अभूत् खलु, तं ध्वनिं श्रुत्वा he was not able to bear that. That's how he just went to the war. So this is how the shloka goes. These are some samasa vigraha padas. So dussaha means like he was unable to bear it. It. Okay. So Bhavokti Alankara in this shloka, what happens? So Bhavokti Alankara is this, I might have explained before also. So through this Alankara, you will have the picturesque description. You will just imagine, oh, what has happened, and this is how that situation might be. So that kind of Alankara is called Swabhavokti Alankara. Uh, 1 minute is there. We'll move towards shloka only. Parikramya alokya chatra. Now he moves little bit and he sees, oh, who is there? Who is there? Oh, aye, एषः अंगराजः समर परिच्छेद परिवृतः शल्यराज सहितः स्वभवनात् निष्क्रम्य इतः एव अभिवर्तते. Now that Sainika is telling, oh, let me see where is that Angaraja. He has come here to inform Karna that Duryodhana has gone to the war. You also go. You shall also go. So this is how he is coming and he is looking for Karna, and he said, "Oh, Esha Angaraja. This is the Angaraja. Esha Samara Parichada Parivritah. He has weared the cloth which can be wear in the war. Samara Parichada means cloth. Parivritah Avrutah. Parichada means vastram. Shalyaraja Sahitah, one who is along with Shalyaraja. Swabhavanat Nishkramya Itaha Eva Abhivartati. He is coming towards me only. So this is how he says. So this is the rule. Na asamsuchitam patram praveshayat. Now that Sainik also, now Karna's entry has to happen. Now he is doing, oh, this is the Karna. Now he is entering. So he has taken his name directly, Angaraja, Shalyaraja Sahita. Now both are coming on stage now. So